वीरः हनुमान्। आञ्जनेयस्य जन्म। बहुभ्यः वर्षेभ्यः पूर्वं सुपर्वगिरौ केसरी नाम कश्चन वानरः निवसति स्म। तस्मिन् पर्वते 60,000 वानराः वसन्ति स्म। तेषां वानराणां नायकः आसीत् केसरी। तस्मिन् पर्वतप्रदेशे प्रभासतीर्थनामकं सरोवरम् आसीत्। कदाचित् तस्मिन् प्रभासतीर्थे शङ्खशबलनामकयोः गजयोः पीडा अधिका जाता। तौ गजौ मुनीन् बहुधा पीडयतः स्म। एतत् ज्ञात्वा केसरी तौ गजौ एकाकी एव मारितवान्। अतः एव तेन केसरी इति नाम प्राप्तम्। केसरी इति सिंहस्य अपरं नाम। एवं सिंहबलः केसरी ब्रह्मचर्यव्रतम् आचरन् घोरेण तपसा देवं सन्तोषितवान्। ततः अपारां शक्तिं प्राप्तवान् चापि। तस्मिन् काले शम्भसादनः नाम राक्षसः तपसा ब्राह्मणं सन्तोष्य त्रिलोकीम् अपि जितवान् आसीत्। गर्वेण व्यवहरन् सः मुनीन्, सिद्धान्, देवताः च पीडयति स्म। तस्य पीडा दिने दिने वर्धते। अतः सात्विकाः तृप्त्या जीवितुं न अर्हन्ति। देवाः अपि किमपि प्रतिकर्तुं न शक्नुवन्ति स्म। अन्ते देवाः सम्भूय ब्रह्मणः समीपं गत्वा शम्भसादनेन क्रियमाणां पीडां विस्तरेण निवेद्य, देवदेव, महादुष्टात् शम्भसादनात् भवता रक्षणीयाः वयं। तस्य दुष्टस्य पीडां सोढुं न शक्नुमः इति निवेदितवन्तः। तस्मिन् एव समये महर्षिः नारदः शम्भसादनस्य समीपं गत्वा उक्तवान्, शम्भसादन, शुभमस्तु। शम्भसादनः नारदं विनयेन नमस्कृत्य पृष्टवान्, मुनिवर्य, कुतः आगमनं भवतः? का विशेषवार्ता इति? राक्षसेश्वर, हेमकूटात् आगच्छन् अस्मि। तत्र अन्यैः देवैः सह आगतः इन्द्रः भवतः मारणार्थं किञ्चित् वानरं नियोजितवान् अस्ति। सः वानरः न साधारणः। अतः एतां वार्तां निवेद्य गन्तुम् अहम् अत्र आगतः। भवता जागरूकेण भवितव्यम् इति सूचितवान् नारदः। एतत् श्रुत्वा घृतेन उद्दीपितः अग्निः इव कोपेन ज्वलन् शम्भसादनः, अहो एवं वा? पराकाः सञ्चरन्तः तिष्ठन्तु इति मया देवेषु कृपा प्रदर्शिता। ते देवाः इदानीं वानरद्वारा मम मरणार्थं प्रयत्नं कुर्वन्तः सन्ति। कथम् एतत् सम्भवेत् इति अहम् अपि पश्यामि। एतावत्पर्यन्तं निर्जीवाः इव स्थिताः देवाः इदानीं कथम् एतावत् धैर्यं प्राप्तवन्तः? मम भुजबलं तैः पूर्णतः न दृष्टम्। इदानीं पश्यन्तु ते इति नारदस्य पुरतः एव गर्जितवान्। नारदः तु नारायण नाम स्मरन् स्वमार्गम् अनुसृतवान्। राक्षसः शम्भसादनः प्रलयकालीनः रुद्रः इव हस्तेन भीतिजनकं खड्गं गृहीत्वा केसरीसमीपं गतवान्। पर्वतस्याः शिलाः पादेन प्रहरन् वीरगर्जनं कृतवान् सः। शम्भसादनस्य वीरगर्जनं विकटाट्टहासं च श्रुत्वा देवाः सर्वे भीताः। तेषु केचन ततः पलायितवन्तः। अन्ये केचन गुहासु केसरिणः पृष्ठतः च निलीय स्थितवन्तः। भीरवः, कुत्र धावन्ति? एकेन एव प्रहारेण भवतः सर्वान् गतप्राणान् करिष्यामि इति वदन् शम्भसादनः अग्रे आगतवान्। तदा केसरी उत्प्लुत्य शम्भसादनस्य अभिमुखं तिष्ठन्, अये दुष्टराक्षस, भवतः मरणं सन्निहितम्। धावताम् अनुधावनेन पौरुषं प्रदर्शितं न भवति। यदि धैर्यं स्यात् तर्हि
आगच्छतु युद्धार्थम् इति उक्तवान्। अये वानराधमा, लज्जास्पदम् एतत्। वीराधिवीरः अहं भवता सह युद्धं कथं कुर्याम्? मया सह युद्धं कर्तुं शिवोऽपि न शक्नोति, किमुत भवान्? शुनकतुल्यं भवन्तं क्षणमात्रेण मारिष्यामि इति वदन् शम्भसादनः खड्गम् उन्नीतवान्। तावता वानरश्रेष्ठः केसरी एकां महाशिलाम् उन्नीय क्षिपन् शम्भसादनस्य खड्गम् अधः पातितवान्। कुपितः शम्भसादनः केसरिणं लक्ष्यीकृत्य गदां क्षिप्तवान्। केसरिणः उरसा घटिता गदा चूर्णीभूय भूमौ पतिता। केसरी तु किञ्चिदपि न व्रणितः। एतेन आश्चर्यम् अनुभवन् शम्भसादनः शूलायुधं प्रयुक्तवान्। केसरी तत् आयुधं गृहीत्वा पादसाहाय्येन भञ्जयित्वा शम्भसादनस्य पुरतः क्षिप्तवान्। राक्षसः खड्गेन केसरिणं प्रहर्तुम् उद्युक्तः। केसरी स्वपुच्छेन प्रहृतवान्। तदा राक्षसस्य हस्तात् च्युतः खड्गः कुत्रापि पतितः। वानरः पादग्रहणपूर्वकम् उन्नीय क्षेप्तव्यः इति आलोच्य अग्रे आगतवान् शम्भसादनः। किन्तु शत्रोः पुरतः अवमाननं भावयन् सः भुजस्पालनेन केसरिणं बाहुयुद्धार्थम् आहूतवान्। केसरी तु दृढया मुष्ट्या राक्षसम् उरसि प्रहृतवान्। एतेन प्रहारेण राक्षसस्य उरसि स्थितानि अस्थीनि सशब्दं भग्नानि। राक्षसः रक्तं वमन् भूमौ पतितवान्। क्षणाभ्यन्तरे गतप्राणः अभवच्च। शम्भसादनस्य मरणात् देवाः नितरां सन्तुष्टाः। प्रपञ्चव्यवहारः यथापूर्वं निर्विघ्नम् अनुवृत्तः। सन्तुष्टाः देवाः केसरिणम् उक्तवन्तः, भोः, इतोपि कियत्कालम् एतत् ब्रह्मचर्यव्रतं? योग्यां कन्यां परिणीय गृहस्थाश्रमी भवतु इति। केसरी एतत् अङ्गीकृतवान्। अनन्तरं देवाः स्वस्थानं गतवन्तः। केसरी योग्यायाः कन्यायाः अन्वेषणम् आरब्धवान्। ब्रह्मा सर्वाङ्गसुन्दरीम् अहल्यां सृष्ट्वा पोषयित्वा तां वधूरूपेण गौतमाय दत्तवान्। ततः अल्पे एव काले तयोः दाम्पत्योः अञ्जना नाम पुत्री जाता। अञ्जना पूर्वस्मिन् जन्मनि विद्याधरस्य पुत्री आसीत्। सा सङ्गीते अद्वितीयं प्रावीण्यं प्राप्तवती आसीत्। स्वगानमाधुर्येण सा प्रपञ्चम् एव वशीकरोति स्म। अतः एव तस्याः सुकण्ठी इति नाम आसीत्। कदाचित् सा सखीभिः सह हिमालयं गता सरोवरे स्नानं समाप्य वृक्षस्य अधः उपविष्टवती आसीत्। तत्समये दिव्यतेजस्कः अग्निः कुत्रापि गच्छन् तया दृष्टः। अग्नेः दिव्यं तेजः दृष्ट्वा सुकण्ठी हसितवती। एतेन कुपितः अग्निः, भवती अग्रिमे जन्मनि वानरपुत्रं प्राप्नोतु इति शापं दत्तवान्। तेषु एव दिनेषु कुञ्जरः नाम वानरः शिवं ध्यायन् तपः आचरन् आसीत्। तस्य तपसा तुष्टः शिवः प्रत्यक्षीभूय, भक्ताग्रेसर, पुत्रप्राप्तियोगः भवतः नास्ति, किन्तु भवता काचित् पुत्री प्राप्यते। तस्यां मम अंशात् उत्पन्नः लोकोत्तरः पुत्रः जायते। सः भवतः वंशस्य उन्नतिं साधयिष्यति इति उक्त्वा अदृश्यतां गतः। कुञ्जरः तु कदा वा मया पुत्री प्राप्येत इति प्रतीक्षमाणः आसीत्। एवं स्थिते कदाचित् गौतमः तस्य समीपम् आगत्य अञ्जनां तस्मै समर्प्य, एषा भवते दातव्या इति शिवस्य आदेशः अस्ति, एतां प्रीत्या वर्धयतु इति उक्त्वा ततः निर्गतवान्। शिवस्य अनुग्रहात् एव एषा प्राप्ता मया इति चिन्तयन्
तया सह सन्तोषेण गृहं गतवान् कुञ्जरः। अञ्जना स्वमातापितरौ विस्मृत्य कुञ्जरं पितरं मन्यमाना कुञ्जरस्य पत्नीं विन्ध्यावतीं मातरं मन्यमाना वर्धते स्म। कालान्तरे सा प्राप्तवयस्का जाता। एतस्याः विवाहः यावत् शीघ्रं निवर्तनीयः इति चिन्तितवान् कुञ्जरः। वानरोत्तमेन केसरिणा अञ्जनायाः सौन्दर्यविषयः श्रुतः। सः वने विहरन्तीं तां दृष्टवान्। लीलया गायन्त्याः तस्याः कण्ठस्य माधुर्यम् आस्वादितं तेन। तस्याः शरीरस्य सुवर्णवर्णां सौन्दर्यातिशयं च दृष्ट्वा केसरी व्यामुग्धः। एषा यदि मम परिणयम् अङ्गीकुर्यात् तर्हि मम जीवने ततोऽप्यधिकः सन्तोषदायकः विषयः न भवेत् इति आलोचितवान् केसरी। अञ्जनाया अपि केसरी दृष्टः एव। दर्शनमात्रेण तस्याम् अनुरागः उत्पन्नः। अनुरागवशात् तस्याः मुखम् आरक्तं जातम्। सा स्वकीयं भावं कथमपि गोपयन्ती अद्य वानरविहारः एतावता अलम् इति सखीः उक्त्वा गृहं प्रति गतवती। केसरी ततः प्रत्यागत्य आप्तान् अञ्जनायाः दर्शनं निवेद्य आत्मानः भावम् अपि निवेद्य तस्याः प्राप्त्यर्थं कः उपायः इति पृष्टवान्। सा कुञ्जरस्य पुत्री, अतः भवतः अनुरागः आस्थाने तु न। कुञ्जरः तां भवते दातुम् अङ्गीकुर्यात्, अतः प्रथमं गत्वा कन्यादानं करोतु इति निवेदयाम। एतत् तेन निराकृतं चेत् बलात् वा ताम् आनयाम। भवान् चिन्तां मा करोतु इति उक्तवन्तः आप्ताः। अनन्तरं केसरिणा प्रेषिताः वानरज्येष्ठाः कुञ्जरसमीपम् आगत्य केसरिणः आशयं निवेदितवन्तः। कुञ्जरः एतं प्रस्तावं सन्तोषेण अङ्गीकृतवान्। केसरी जामाता भवति यत् तत् मम सौभाग्यम् इति उक्तवान् सः। अनन्तरं शुभे मुहूर्ते शास्त्रोक्तक्रमेण अञ्जनाकेसरिणोः विवाहः सवैभवं प्रवृत्तः। किन्तु बहोः कालात् अनन्तरम् अपि तयोः दाम्पत्योः अपत्यं न जातम्। सन्तानापेक्षिणौ अञ्जनाकेसरिणौ अनेकानि व्रतानि उपवासान् च आचरितवन्तौ। वायुदेवः पूजितः चेत् पुत्रप्राप्तिः स्यात् इति केनचित् ज्येष्ठेन सूचितम्। अतः अञ्जना वायुदेवं ध्यायन्ती तपः कृतम् इष्टवती। केसरी एतद्विषये स्वसम्पत्तिं प्रदर्शयन् पुञ्जकस्थननामके प्रदेशे तां तपोनिमित्तम् उपवेशितवान्। निश्चलभक्त्या वायुदेवं ध्यायन्ती अञ्जना तपः आरब्धवती। तस्याः तपसा सन्तुष्टः वायुदेवः दिव्यम् एकं फलं तस्याः अङ्के पातयित्वा ततः निर्गतवान्। तद्दिव्यं फलं खादतु इति ध्यानस्तां ताम् अगोचररूपी वायुः आदिष्टवान्। सा तत् फलं खादितवती। अनन्तरं तस्यां गर्भचिह्नानि दृष्टानि। गर्भः दिने दिने वर्धमानः अस्ति। कदाचित् सा असह्यया वेदनया पीडिता अभवत्। तदा काचित् अशरीरवाणी श्रुता। वत्से, चिन्तां मा करोतु। पूर्वं शिवेन वायुदेवाय एकम् अपूर्वं फलं दत्तम् आसीत्। तदेव फलं वायुदेवेन भवत्यै दत्तं। तत् फलं भवत्या खादितम्। अतः शिवस्य अंशः भवत्याः गर्भे अस्ति। एवं भवती वायुदेवस्य साहाय्येन गर्भिणी जाता। अतः भवत्यां जायमानः शिशुः वायुसुतत्वेन ख्यातः भविष्यति। असदृशं सामर्थ्यं प्राप्यते तेन। तादृशस्य पुत्रस्य माता भवती कीर्तिमती भविष्यति इति। एतदनन्तरक्षणे वायुदेवः तस्याः पुरतः प्रत्यक्षीभूय, अञ्जनादेवी,
अशरीरवाणी मिथ्याना भवती चिन्तां मा करोतु गृहं गत्वा पतिं प्रवृत्तं सर्वं निवेदयतु इति उक्त्वा ततः अदृश्यः अभवत्। तस्याः वेदना अपि उपशान्ता। अञ्जना गृहं गत्वा पतिं केसरिणं प्रवृत्तं समग्रं निवेदितवती। एतत् सर्वं श्रुत्वा केसरी नितरां सन्तुष्टः। ततः एकवर्षाभ्यन्तरे अञ्जना पुत्रं प्रसूतवती। तत्समये देवदुन्दुभयः ध्वनिताः अभवन्। अञ्जनायाः उपरि शिशोः उपरि च पुष्पाणां वृष्टिः जाता। पुत्रस्य मुखस्य दर्शनेन सन्तुष्टः केसरी उत्सवम् आचरन् सर्वान् सन्तोषितवान्। शिशोः बुभुक्षा अधिका। यद्यद् दृष्टं तत्सर्वं खादितुम् उद्युक्तः भवति कदाचित् अञ्जनीदेवी शिशुं पल्लवैः निर्मिते तल्पे शाययित्वा फलानि आनेतुं वनं गतवती आसीत्। शिशुः तदा एव गमनम् अभ्यासयन् आसीत्। मातरम् अनुसरन् सः विना शब्दं पर्णशालातः बहिः आगतवान्। पूर्वस्यां दिशि उदयाचलम् आरुह्य अरुणाकिरणान् प्रसारयन् उपरि आगच्छन् अस्ति सूर्यः। अञ्जनापुत्रः एषः शिशुः अरुणकान्तियुक्तं सूर्यं फलं भावितवान्। तत् फलं गृहीत्वा मुखे स्थापनीयम् इति निश्चित्य सः आकाशमार्गेण प्रस्थितवान्। सूर्यम् उद्दिश्य गच्छन्तम् एतम् अल्पवयस्कं बालं दृष्ट्वा यक्षाः, राक्षसाः, नागाः च आश्चर्यचकिताः। प्रलयकालः सन्निहितः इति भावयन्तः ते। रुद्रस्य नूतनः अवतारः एषः इति चिन्तितं तैः। अञ्जनापुत्रं दृष्ट्वा भीतान् उक्तवान् सूर्यः, एषः आञ्जनेयः ईश्वरस्य अंशं प्राप्य लोकोद्धारार्थं जन्म प्राप्तवान् अस्ति। एतस्य अपूर्वं बलम् अस्ति। मां फलं भावयन् सः भ्रमवशात् मत्समीपम् आगच्छन् अस्ति। एतस्य एतादृशेन व्यवहारेण लोकस्य न कापि हानिः, अतः कस्यापि कापि भीतिः मास्तु इति। फलभ्रान्त्या आगच्छन्तं हसन्मुखं बालं दृष्ट्वा सूर्यः नितरां सन्तुष्टः। सः स्वतापं न्यूनं कृतवान्। तावता तत्र आगतः आञ्जनेयः सूर्यं मुखे न स्थापितवान्, किन्तु तापम् अनुभूय तं मुखात् बहिः आनीतवान्। कोपेन मुष्ट्या सूर्यं ताडितवान्। सूर्यः तु एतादृश्य बालचेष्टया नितराम् आनन्दम् अनुभवति। तच्च अमावास्यादिनम्। राहुः सूर्यं ग्रसितुम् अग्रे आगतवान्। राहोः घोरं रूपं दृष्ट्वा आञ्जनेयः आक्रोशनं कृतवान्। एतत् आक्रोशनं श्रुत्वा भीतः राहुः ततः पलाय्य इन्द्रसभायां स्थितवान्। इन्द्रसभायां विद्याधराः इन्द्रं स्तुवन्तः आसन्। इन्द्रः सिंहासने उपविष्टवान् आसीत्। राहुः इन्द्रस्य पुरतः स्थित्वा, अये इन्द्र, लोके महान् उत्पातः जातः अस्ति। भवान् तु विनोदैः सन्तोषम् अनुभवन् कालं सुखेन यापयन् अस्ति। किं प्रवृत्तम् इति पृष्टवान् इन्द्रः। अद्य मम उत्सवदिनं खलु। अहं सूर्यस्य ग्रहणार्थं यदा गतः तदा अपरः राहुः सूर्यं गृहीतवान् अस्ति। भवान् एतत् न जानाति इति तु महते आश्चर्याय इति। अथवा भवान् जानन् अपि अजानन् इव व्यवहरति वा इति कोपं मिश्रितेन स्वरेण पृष्टवान् राहुः। इन्द्रः आश्चर्यम् अनुभवन्, अपरः राहुः कुत्र सः, प्रदर्शयतु तावत् इति वदन् वज्रायुधं गृहीत्वा ततः प्रस्थितवान्। राहुः तम् अनुसृतवान्। अनुवर्तते।